गन्धद्वारान्ध्रादर्शाम् नित्यपुष्टाम् करेशनीम् ईश्वरीयम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाभोचम् वाचा सत्यमशीमहि पशूनागुम् रूपमन्यस्य मयि श्रियसाम् विशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियम् वासयामि कुले मातरं पद्ममालिनीम् आपःसृजन्तु सिग्नानि चिक्लेतवसमे गृहे ऋषदेवी मातरं श्रियम् वासयामि कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यत्करणीं यष्टं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः ताम् आवाह जातवेदो लक्ष्मीं वनगामिनीं तस्यां हिरण्यं प्रभुत्वं गावो ध्याशोय विन्देयं पुरुषानहम् यशचिप्रयतो विभुजादान्मन्महम् चर्चपर्चदत्तं च श्रीकामसततं जपेत आनन्दाकर्तमच्छैव चिक्लेत इति विश्रुताः ऋषेत्रे त्रया पुत्रा स्वयं श्रीदेवीरेवता पद्मासने पद्मगुरु पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षेण सौख्यं लभाम्यहम् अश्वदाये च गोधाये धनधाये महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रा पौत्रा धनं धान्यम् अक्षक्षाविरदेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्नि